श्रीगणेशदारिद्र्यदहनस्तोत्रं। सुवर्णवर्णसुन्दरं सितैकदन्तबन्धुरं गृहीतपाशकाङ्कुशं वरप्रदाभयप्रदम्। चतुर्भुजं त्रिलोचनं भुजङ्गमोहवीतिनं प्रफुल्लवारिजासनं भजामि सिन्दूराननम्। किरीटहारकुण्डलं प्रदीप्तबाहुभूषणं प्रचण्डरत्नकङ्कणं प्रशोभिताङ्घ्रियष्टिकम्। प्रभातसूर्यसुन्दराम्बरद्वयप्रधारिणं सरलहेमनूपुरं प्रशोभिताङ्घ्रिपङ्कजम्। सुवर्णदण्डमण्डितप्रचण्डचारुचामरं गृहप्रतीर्णसुन्दरं युगक्षणं प्रमोदितम्। कवीन्द्रचित्तरञ्जकं महाविपत्तिभञ्जकं षडक्षरस्वरूपिणं भजेद्गजेन्द्ररूपिणम्। विरिञ्चि विष्णुवन्दितं विरूपलोचनस्तुतिं गिरीशदर्शनेच्छया समर्पितं पराशया। निरन्तरं सुरासुरैः सपुत्रवामलोचनैः महामकेष्टमिष्टकर्मसु भजामि तुन्दिलम्। मदौगलुब्धचञ्चलार्कमञ्जुगुञ्जितारवं प्रबुद्धचित्तरञ्जकं प्रमोदकर्णचालकम्। अनन्यभक्तिमानवं प्रचण्डमुक्तिदायकं नमामि नित्यमादरेण वक्रतुण्डनायकम्। दारिद्र्यविद्रावणमासु कामदं स्तोत्रं पठेदेतदजसहस्रमादरात्। पुत्री कलत्रस्वजनेषु मैत्री पुमान्मवेदेकवरप्रसादात्। इति श्रीमच्छङ्कराचार्यविरचितं श्रीगणपतिस्तोत्रं सम्पूर्णम्।